सिद्धीभ्यो। श्री वीतरागाय नमः। ॐ नमो अर्हते भगवते श्रीमते श्री महावीर तीर्थंकराय एकादश गणधर परवेष्टिताय शुक्ल ध्यान पवित्राय सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोक्य मही व्याप्ताय अनंत संसार चक्र परिमर्दिनाय अनंत दर्शिनाय अनंत ज्ञानाय अनंत वीर्याय अनंत सुखाय त्रैलोक्य वशंकराय सत्य ज्ञानाय सत्य ब्रह्मणे प्रभामंडल मंडिताय ऋषि यारिका श्रावक श्राविका प्रमोक्षतो संगोत्सर्ग विनाशिनाय घातीकरम विनाशिनाय अघातीकरम विनाशिनाय अपवायम अस्माकम आज के शांति धारा पुण्यार्जक प्रसारण पुण्यार्जक संपूर्ण विश्व भारतवर्ष राजस्थान प्रांत जिलांतर्गते नगरवासिना प्रबंध कारणे कमेटी टीवी एवं फेसबुक के समक्ष देख रहे देश विदेश के आप सभी भक्तगण, यहाँ उपस्थित सभी भक्तगण, सब परिवार अपवायम छिंदी छिंदी विंदी विंदी मृत्यो अतिकाम रतिकाम क्रोधम सर्वोत्सर्गम सर्वविघ्नाम सर्वभयाम सर्वराजभयाम सर्वचोरभयाम सर्वदुष्टभयाम सर्वमृगभयाम सर्वात्मचक्रभयाम सर्वपरमंत्राम सर्वशूलरोगम सर्वक्षयरोगम सर्वगुष्ठरोगम सर्वक्रूररोगम सर्वनरमारीम सर्वगजमारीम सर्व अश्वमारीम सर्वगोमारीम सर्वमहिष्मारीम सर्वधान्यमारीम सर्ववृक्षमारीम सर्वगुल्ममारीम सर्वपत्रमारीम सर्वपुष्पमारीम सर्वफलमारीम सर्वराष्ट्रमारीम।